अथ 12 सर्गः। एतच्च वचनम् श्रुत्वा सुग्रीवस्य सुभाषितम् प्रत्ययार्थम् महातेजा रामो जग्राह कार्मुकम्। स गृहीत्वा धनुर्घोरम् शरमेकम् च मानदः सालमुद्दिश्य चिक्षेप पूरयन् सर्वैर्दिशः। स विसृष्टो बलवता बाणः स्वर्णपरिष्कृतः भित्त्वा सालान् गिरिप्रस्थम् सप्तभूमिम् विवेशः। सायकस्तु मुहूर्तेन सालान् भित्त्वा महाजवः निष्पत्य च पुनस्तूर्णम् तमेव प्रविवेशः। तान् दृष्ट्वा सप्त निर्भिन्नान् सालान् वानरपुङ्गवः रामस्य शरवेगेन विस्मयम् परमम् गतः। समूर्ध्नान्यपतद्भूमौ प्रलम्बीकृतभूषणः सुग्रीवः परमप्रीतो राघवाय कृताञ्जलिः। इदम् चोवाच धर्मज्ञम् कर्मणा तेन हर्षितः रामम् सर्वास्त्रविदुषाम् श्रेष्ठम् शूरमवस्थितम्। सेन्द्रानपि सुरान् सर्वान् त्वम् बाणैः पुरुषर्षभ समर्थः समरे हन्तुम् किम् पुनर्वालिनम् प्रभो। येन सप्त महासाला गिरिर्भूमिश्च दारिताः बाणेनैकेन काकुत्स्थस्थाता ते कोरणाग्रतः। अद्य मे विगतः शोकः प्रीतिरद्य परा मम सुहृदम् त्वाम् समासाद्य महेन्द्रवरुणोपमम्। तमद्यैव प्रियार्थम् मे वैरिणम् भ्रातृरूपिणम् वालिनम् जहि काकुत्स्थमया बद्धोऽयमञ्जलिः। ततो रामः परिष्वज्य सुग्रीवम् प्रियदर्शनम् प्रत्युवाच महाप्राज्ञो लक्ष्मणानुगतम् वचः। अस्माद्गच्छाम किष्किन्धाम् क्षिप्रम् गच्छ त्वमग्रतः। गत्वा चाह्वय सुग्रीववालिनम् भ्रातृगन्धिनम् सर्वे ते त्वरितम् गत्वा किष्किन्धाम् वालिनः पुरीम्। वृक्षैरात्मानमावृत्य ह्यतिष्ठन् गहने वने सुग्रीवोऽप्यनदद्घोरम् वालिनोऽह्वानकारणात् गाढम् परिहितो वेगान्नादैर्भिन्दन्निवाम्बरम्। तम् श्रुत्वा निनदम् भ्रातुः क्रुद्धो वाली महाबलः निष्पपात सुसंरब्धो भास्करोस्ततटादिव। ततः सुतुमुलम् युद्धम् वालिसुग्रीवयोरभूत् गगने ग्रहयोर्घोरम् बुधाङ्गारकयोरिव। तलैरशनिकल्पैश्च वज्रकल्पैश्च मुष्टिभिः जघ्नतुः समरेऽन्योन्यम् भ्रातरौ क्रोधमूर्च्छितौ। ततो रामो धनुष्पाणिस्तावुभौ समुदैक्षत अन्योन्यसदृशौ वीरावुभौ देवाविवाश्विनौ। यन्नावगच्छत् सुग्रीवम् वालिनम् वापि राघवः ततो न कृतवान् बुद्धिम् मोक्तुमन्तकरम् शरम्। एतस्मिन्नन्तरे भग्नः सुग्रीवस्तेन वालिना अपश्यन् राघवन्नाथमृष्यमूकम् प्रदुद्रुवे। क्लान्तो रुधिरसिक्ताङ्गः प्रहारैर्जर्जरीकृतः वालिनाभिद्रुतः क्रोधात् प्रविवेश महावनम्। तम् प्रविष्टम् वनम् दृष्ट्वा वाली शापभयात्ततः मुक्तो ह्यसि त्वमित्युक्त्वा स निवृत्तो महाबलः। राघवोऽपि सह भ्रात्रा सह चैव हनूमता तदेव वनमागच्छत् सुग्रीवो यत्र वानरः। तम् समीक्ष्यागतम् रामम् सुग्रीवः सह लक्ष्मणम् ह्रीमान् दीनमुवाचेदम् वसुधामवलोकयन्। आह्वयस्वेति मामुक्त्वा दर्शयित्वा च विक्रमम् वैरिणा घातयित्वा च किमिदानीम् त्वया कृतम्। तामेव वेलाम् वक्तव्यम् त्वया राघव तत्त्वतः। वालिनम् न निहन्मीति ततो नाहमितो व्रजे। तस्य चैवम् ब्रुवाणस्य सुग्रीवस्य महात्मनः करुणम् दीनया वाचा राघवः पुनरब्रवीत्। सुग्रीवः श्रूयताम् तात क्रोधश्च व्यपनीयत कारणम् येन बाणोऽयम् समया न विसर्जितः। अलङ्कारेण वेषेण प्रमाणेन गतेन च त्वम् च सुग्रीववाली च सदृशौ स्तः परस्परम् स्वरेण वर्चसा चैव प्रेक्षितेन च वानर विक्रमेण च वाक्यैश्च व्यक्तिम् वाम् नोपलक्षये
ततोऽहम् रूपसादृश्यान्मोहितो वानरोत्तमा नोत्सृजामि महावेगम् शरम् शत्रुनिबर्हणम् जीवितान्तकरम् घोरम् सादृश्यात्तु विशङ्कितः मूलघातो ननौ स्याद्धिद्वयोरिति कृतो मया त्वयि वीरविपन्ने हि अज्ञानाल्लाघवान्मया मौढ्यम् च मम बाल्यम् च ख्यापितम् स्यात् कपीश्वर दत्ताभयवधो नाम पातकम् महदद्भुतम् अहम् च लक्ष्मणश्चैव सीता च वरवर्णिनी त्वदधीना वयम् सर्वे वनेऽस्मिन् शरणम् भवान् तस्माद्युध्यस्व भूयस्त्वम् मामाशङ्कीश्च वानरा एतन्मुहूर्ते तु मया पश्य वालिनमाहवे निरस्तमिषुणैकेन चेष्टमानम् महीतले अभिज्ञानम् कुरुष्वत्वमात्मनो वानरेश्वर येन त्वामभिजानीयाम् द्वन्द्वयुद्धमुपागतम् गजपुष्पीमिमाम् फुल्लामुत्पाट्य शुभलक्षणा कुरु लक्षणकण्ठेऽस्य सुग्रीवस्य महात्मनः ततो गिरितटे जातामुत्पाट्य कुसुमायुताम् लक्ष्मणो गजपुष्पीम् ताम् तस्य कण्ठे व्यसर्जयत् सतया शुशुभे श्रीमान् लतया कण्ठसक्तया मालयेव बलाकानाम् ससन्ध्य इवतो यदः विभ्राजमानो वपुषा रामवाक्यसमाहितः जगामसः रामेण किष्किन्धाम् पुनरापसः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 12 सर्गः।